ओम नमः शिवाय। दर्शेनागं प्रसदसि जनना कमलालये काश्यान्तमरणान्मुक्तिः स्मरणादरुणाचले करुणापूरितापाङ्गं शरणागतवत्सलं तरुणेन्दुजटामौलिं स्मरणादरुणाचलम् समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणादरुणाचलम् काञ्चनप्रतिमाभासं वाञ्छितार्थफलप्रदं मां च रक्ष सुराध्यक्षं स्मरणादरुणाचलम् बद्धचन्द्रजटाजूटमत्तनारीकलेबरं वर्धमानदयाम्बोधिं स्मरणादरुणाचलम् काञ्चनप्रतिमाभासं सूर्यकोटिसमप्रभं बद्धव्याघ्रपुरीध्यानं स्मरणादरुणाचलम् शिक्षयाखिलदेवारिभक्षितक्ष्वेलकन्धरं रक्षयाखिलभक्तानां स्मरणादरुणाचलम् अष्टभूतिसमायुक्तमिष्टकामफलप्रदं शिष्टभक्तिसमायुक्तां स्मरणादरुणाचलम् विनायकसुराध्यक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलम् मन्दारमल्लिकाजातिकुन्दचम्पकपङ्कजैः इन्द्रादिपूजितां देवीं स्मरणादरुणाचलम् सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुखाम्भोजं स्मरणादरुणाचलम् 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 इति श्री अरुणाचलाष्टकं सम्पूर्णम्।